क्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। भूवादयो दातवः भूवादयो दातवः सनाद्यन्ता धातवः सनाद्यन्ता धातवः धात्वादेहे शरसः धात्वादेशः नो नः नो नः इति दोनुं धातोः इदितोनुं धातोः ऋतयुद्धातोः ऋतैर्धातोः पधायाश्च उपधायाश्च उदोष्ट्यपूर्वस्य उदोष्ट्यपूर्वस्य र्वोर्पधाया दीर्घैकः ऋवोरुपधाया दीर्घ इकः हलि च हलि च उपधायां च उपधायां च प्रत्ययः प्रत्ययः परश्च परश्च आद्युदातश्च आद्युदात्तश्च धातोरेकाचो हलादेख्या समभिघातेयम् धातोरेको हलादे क्रिया समभिहारेयम् धातोः धातोः लस्य लस्य तिप्तस्य सिप्तस्तभिप्स्मस्त आतां च तासातां दुम् इत्वगि मगिङ् तिंशित् सार्वधातुकम् आर्धधातुकम् शेषः शेषः लिच्छ लिङ्गाशिषि लिङ्गाशिषे लः परस्मैपदम् लः परस्मैपदम् तङ्गानावात्मनेपदम् तङ्गानात्मनेपदम् तिङस्त्रीणि त्रीणि प्रथममध्यमोत्तमाः
तिङस्त्रीणि प्रथममध्यमोत्तमाः तान्येकवचन द्विवचन बहुवचनान्येकशः तान्येकवचन द्विवचन बहुवचनान् एकशः बहुषु बहुवचनम् बहुषु बहुवचनम् एकयोर्द्विवचनैकवचने द्वयोर्द्विवचनैकवचने विभक्तिश्च विभक्तिश्च युष्मद्विपपदे समानाधिकरणे स्थानिन्यपि मध्यमः युष्मद्विपदे समानाधिकरणे स्थानिन्यपि मध्यमः अस्मद्युत्तमः अस्मद्युत्तमः शेषे प्रथमः शेषे प्रथमः अनुदात्तङ्गित आत्मनेपदम् अनुदात्तनित आत्मनेपदम् भावकर्मणोः भावकर्मणोः पूर्ववत्सनः पूर्ववत्सनः आम् प्रत्ययवत् कृञोऽनुप्रयोगस्य आम् प्रत्ययवत् कृञोऽनुप्रयोगस्य स्वरितङ्गितकर्तृभिप्राये क्रियाफले स्वरितनिधकर्तृभिप्राये क्रियाफले निश्चश्च निश्चस्य येषात् कर्तरि परस्मैपदम् शेषात् कर्तरि परस्मैपदम् लः कर्मणि च भावे च कर्मकेभ्यः लः कर्मणि च भावे कर्मकेभ्यः तिङन्त क्रिययाः प्रवेशस्य पूर्वं काश्चित् संज्ञाः अवश्यं ज्ञातव्याः। प्रथमसंज्ञा अस्ति धातवः। धातवः इति संज्ञा। ये धातवः चेत् भूवादयो धातवः। ये धातवः औपदेशिकरूपेण धातुपाठे पाणिनिमहर्षिणा पाठ्यन्ते ते धातवः। 3,000 धातवः सन्ति। तत्रापि न तु औपदेशिकधातवः सन्ति, किन्तु नूतनधातूनाम् उत्पत्तिः अपि केचित् प्रत्ययाः सन्ति। तैः योजनेन धातोः अथवा प्रातिपदिकेभ्यः धातवः सिद्ध्यन्ते। ते अपि धातवः एव। तदर्थं सूत्रं रचितं सनाद्यन्ताः धातवः इति। सन् इति आरभ्य ये प्रत्ययाः 12 प्रत्ययाः सन्ति, तेषां धातोः योजनेन धातोः अथवा प्रातिपदिकात् नूतनधातवः सिद्ध्यन्ति। ते आतिदेशिकधातवः। सन् अस्ति, निच्, निङ्, आय, निङ् इति केचित् आदधातुकप्रत्ययाः सन्ति। क्यच्, क्यं, क्यश्, क्यप् सर्वप्रातिपदिकेभ्यः क्यप् इति केचित् प्रत्ययाः सन्ति। ते प्रातिपदिकेभ्यः भवन्ति। प्रातिपदिकात् धातुः सिद्ध्यति। ते सुब्धातवः इति नाम्ना ज्ञायते। सुब्धातवः अथवा नामधातवः, नाम धातुः धातवः इति।
ते अपि धातवः एव सनातन्ता धातवः। धात्वादेः शः सः औपदेशिक धातोः आदिष्ट शकारस्य शकारादेशं कृत्वा एव प्रत्ययस्य योजनम् अङ्गकार्याणि सर्व इत्यादि कार्याणि भवन्ति धात्वादिके शः सः। तत्रापि केचित् धातवः सन्ति आदि मूर्धन्यषकारः आदिवर्णरूपेण, किन्तु तस्य सकारादेशः न भवति। उदाहरणार्थं ष्टिव् धातुः अस्ति। ष्टिव् इति धातुः दिवादिगणे अस्ति। यथा द्विव् धातोः रूपं दीव्यति भवति तद्वत् ष्टिव् धातोः रूपं सीव्यति तद्वत् ष्टिव् धातोः रूपं स्टीव्यति। स्टीव् इत्युक्ते टु स्पिट्, स्टीव्यति। तत्र सकारादेशः न भवति इति केचित् अपवादाः धातवः अपि सन्ति। अनन्तरं नोनः धात्वादेः आदिस्थ मूर्धन्यनकारस्य स्थाने दन्त्यनकारादेशः भवति। अनन्तरम् इदितोनुं धातुः यस्मिन् धातौ इकारः इत्वर्णेन अस्ति सः धातुः इदित् धातुः। यदि धातुः इदित् धातुः तर्हि नुम् भवति। नुम् इति आगमः, मित्तागमः। अतः नुम् तचोन्त्यात् परः इति सूत्रेण अन्त्य अचः परः नुम् भवति। तदपि धातुः एव। यद्यपि धातोः किञ्चित् परिवर्तनं भवति तथापि एकदेशविकृतम् इति परिभाषया तदपि धातुसंज्ञामेव, तस्यापि धातुसंज्ञा एव अस्ति। उदाहरणार्थं कपि इति धातुः अस्ति, तस्य रूपं कम्। कपि धातुः औपदेशिकधातुः, कम् तदपि धातुः एव। महं कृत्वा अपदान्तमकारस्य अनुस्वारादेशः अनन्तरं परस्वर्णः कृत्वा कम्प् इति रूपं, तदपि धातुः एव। ऋतः इति धातोः यस्मिन् धातौ ऋवर्णः ऋकारः इत्वर्णेन अस्ति सः धातुः ऋतः। अन्ते ऋकारान्तधातूनां, क्षम्यताम्, अत्र ऋकारः न तु इत्वर्णः, क्षम्यताम्। ऋतः इत्युक्ते तत्तु ऋदित् धातुः, ऋतः धातुः ऋकारान्तधातूनाम् तत्र आदेशः भवति इत् आदेशः। इत्युक्ते इकारः एव, तकारः उच्चारणार्थमेव अस्ति। अकारः ऋत इत् धातोः इत् इति सन्धिं कृत्वा जश् सन्धिं कृत्वा दकारः भवति। अतः इत्युक्ते इकारः एव, तत् इत्वर्णः। ऋकारान्तधातूनां न तु ऋकारः इत्वर्णः, क्षम्यताम्, कर्तव्यं। ऋकारान्तधातूनाम् इकारः आदेशो भवति। अत्र तकारः न तु करणार्थम् अस्ति, तु केवलम् उच्चारणार्थम् एव तकारः। किमर्थं तपरकरणं न करोति अत्र तकारः? कोऽपि वदतु। उरण्ड्रपरः इति परिभाषया न न न न तद् मम प्रश्नः तत् न। किमर्थम् अत्र तकारः उच्चारणार्थं स्थितम् अस्ति, न तु तपरकरणं करोति? तकारः अत्र तपरकरणार्थं न उक्तं, किन्तु उच्चारणार्थम् एव उक्तम् अस्ति। किमर्थम्? वदतु कोऽपि।
अण्णुदित् सवर्णस्य च प्रत्ययः इति सवर्णग्राहकसूत्रम् पूर्वं गतयुगे अस्माभिः दृष्टम्। दृष्टं वा न? Yes. अणुदित् सवर्णस्य च प्रत्ययः अन्वर्णः उदित् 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 चिन्ता मास्तु, उदित् वर्णः अन्वर्णः। यदि अन्वर्णः अप्रत्ययः इत्युक्ते न तु आदेशः, आदेशं वर्जयित्वा सूत्रे अन्वर्णः अस्ति चेत् तस्य स्वर्णवर्णाः अपि तस्य अन्वर्णस्य सवर्णरूपाणि अपि स्वीकर्तव्यानि। उदाहरणार्थम् इको यनचि इति सूत्रमस्ति। इकः यन् अचि। इकः पदस्य का विभक्तिः? इको यनचि तु षष्ठी जानीमः विभक्ति। किल, षष्ठी विभक्तिः। इकः अस्य सूत्रस्य वृत्तिः कथं भवति? वृत्तिः वदतु। इकः यन् अचि इकः स्थाने इकः स्थाने यनादेशः भवति। यनादेशः भवति अचि परे असवर्ण अचि परे असवर्ण अचि परे इत्युक्ते अत्र इकः इति स्थानि षष्टि, यन् आदेशः प्रथमा विभक्तिः, अचि परसप्तमी। अत्र आदेशः कः? यन्। के यन् प्रत्याहारे अंतर्भवन्ति? यकार, वकार, रेफ, लकार। इकः वर्णे इक् प्रत्याहारे केवलं रस्वैकार उकार रस्वकार रस्व ऋकार रस्वलकार लकारः वा? केवलं चत्वारः वर्णाः एव सन्ति वा इक प्रत्याहारे? दीर्घवर्णः अपि। दीर्घवर्णानामपि अत्र अस्मिन् प्रत्याहारे सन्ति इति ज्ञातव्यम्। न तु केवलम् इ उ इ न तु केवलं दीर्घ अपि। इकारस्य कति सवर्णाः सन्ति? 18 सवर्णाः सन्ति। 18 सवर्णा लेटर्स्। इकारस्यापि तद्वत्। ऋकारस्य कति सवर्णाः सन्ति? 30 ऋलुवर्णयोः मितः सावर्ण्यमाच्यम् इति वार्तिकेन परस्पर सवर्णौ ऋकार लकारौ। अतः ऋकारस्य 18 सवर्णाः, लकारस्य 12 आगत्य ऋकारस्य 30 सवर्णाः लकारस्य। एते सर्वे इत् प्रत्याहारस्य अंतर्भवन्ति। इत् प्रत्याहारे अंतर्भवति किल? तद्वत् अचि अपि। अचि इत्युक्ते अच् तत्र न तु केवलं दीर्घः, अन्ये सवर्णाः अपि। किन्तु भाषायां केवलं दीर्घवर्णस्य एव दीर्घवर्णस्य एव प्रयोगः भवति। न तु लुतवर्णस्य अथवा स्वर्णवर्णानाम् इत्युक्ते अनुदात उदात स्वरित एतेषां प्रयोगः भाषायां न दृश्यते, नास्ति। अतः एव अस्माभिः ह्रस्व इकारः दीर्घ
इकारः इति। केवलं ह्रस्ववर्णाः दीर्घवर्णाः एव स्वीकर्तव्याः तेषु सवर्णवर्णेषु। अतः इकः इति युक्ते इ उ ऋ लृ लकारस्य दीर्घवर्णः नास्ति तद्वत् अचि। किन्तु यन् अस्ति, यन् तत्र यकारस्य सवर्णवर्णः अस्ति वा नास्ति वा? नास्ति। अस्ति। किमर्थं नास्ति? चकारः अनुनासिक यन् वर्णः अस्ति। अस्ति। ओके। रेपस्य नास्ति। रेपस्य अनुनासिकवर्णः नास्ति। रेपस्य सवर्णः नास्ति। वकारस्य अनुनासिकवकारः अस्ति। तद्वत् लकारस्य अपि अस्ति एव लकारस्य। अतः अत्र यन् इति आदेशे कति वर्णाः सन्ति? य य व ल ल रेप इति 7 वर्णाः सन्ति। तत्रापि यकारस्य सवर्णवर्णः अस्ति, यकारस्य वकारस्य लकारस्य। इदानीं सन्धिकार्ये यदा यन् आदेशः भवति तत्र सवर्णस्यापि ग्रहणं भवति वा न भवति? यदि सवर्णस्यापि ग्रहणं भवति तर्हि द्वौ आदेशौ भवतः एकस्मिन् स्थाने तत् न इष्टम्। आसन्दः तु एकः एव आसन्दः अस्ति। कथं तस्मिन् आसन्दे द्वौ पुरुषौ उपवेष्टुं शक्यते? न शक्यते किल? तद्वत् स्थाने एकस्मिन् स्थाने एकस्यादेशः एव भवितुम् अर्हति। अतः आदेशस्य सवर्णग्रहणं न भवति। तदर्थमेव अणुदित् सवर्णस्य च प्रत्ययः इति सूत्रम् उक्तम्। अवगम्यते किं वदामि इति? अतः आदेशस्य अनुदित् सवर्णस्य च प्रत्यय इति सूत्रेण आदेशस्य सवर्णग्रहणं न भवति इति सूत्रम् सूत्रेण ज्ञातुं शक्यते। अतः अत्र तकारः कदा प्रयुज्यते? तपरस्तत्कालस्य इति सूत्रेण यदा तकारः योज्यते वर्णेन सह तेन ज्ञातुं शक्यते सवर्णस्य ग्रहणं न इष्टं, केवलं तद्वर्णस्य एव ग्रहणं भवति। यदा इष्यते तस्य वर्णस्य एव तदर्थं तकारः वर्णेन सह योजनं कृत्वा इत् उत् इत्यादि भवति। किन्तु अत्र इति आदेशस्य सवर्णग्रहणं न भवति एव। किमर्थं? तकारः अस्ति। न तु तपरकरणार्थं किन्तु उच्चारणार्थम् एव अस्ति इति ज्ञातुं शक्यते। अतः तकारः केवलम् उच्चारणार्थम् एव। अवगम्यते किं वदामि? ऋतः इदातोः। अतः ऋतः षष्ठी इत् प्रथमा एकवचनं। यस्य पदस्य प्रथमा विभक्तिः भवति सः आदेशः भवति। आदेशस्य सवर्णग्रहणं न भवति। यद्यपि न भवति तथापि तकारः अस्ति। किमर्थं? न तु तपरकरणार्थं किन्तु उच्चारणार्थम् एव। अतः तकारः उच्चारणार्थम्, आदेशः तु इकारः एव। ऋकारस्य, अतः ऋकारान्तस्य धातोः अन्त्यवर्णस्य ऋकारस्य स्थाने अलोन्त्य इति परिभाषया
अन्त्यवर्णस्य ऋकारस्य स्थाने इकारः आदेशः भवति। यदा इकारः भवति तदा उरन्ध्रप्रः इति परिभाषया रेपः अपि किं करणीयं, योजनीयम्। इर् इति आदेशः भवति। तदेव अर्थः अस्य सूत्रस्य। ऋतः इत्धातोः उपधावर्णस्य यदि ऋकारः उपधा इत्युक्ते अलोन्त्यात् पूर्वपद अन्त्यवर्णात् पूर्वपद तत्र तस्मिन् स्थाने वर्तते, तथापि इकारादेशः भवति। इकारः आदेशः यदा अन् स्थाने भवति तत्र रेपः अपि परः भवति। रपरः रेपः परः भवति आदेशेन सह अथवा आदेशस्य परः भवति। अतः उपधायाश्च उपधा ऋकारस्य उदोष्ट्यपूर्वस्य इति सूत्रेण यदि ओष्ट्यवर्णः पूर्ववर्णः अस्ति, पूर्ववर्णः तत्र ऋकारस्य स्थाने न तु इकारादेशः किन्तु उकारः उर् आदेशः भवति। ओष्ट्यपूर्वस्य ऋकारान्तस्य धातोः उकार उत् आदेशः भवति। ऋर्वोरुपधायाः दीर्घः इकः अत्रापि धातुः इति पदम् अनुवृत्तिरूपेण पूर्वसूत्रात् आगच्छति। रेपान्त अथवा वकारान्त धातुः अथवा धातुः यदा अन्ते भवति, पदस्य अन्ते, तदा पूर्ववर्णः उपधायाः इकः, यदि उपधावर्णः इकः अस्ति तस्य दीर्घादेशः भवति। अतः रुवोरुपधायाः दीर्घः इति। हलिच इति यद्यपि पदान्ते नास्ति, पूर्वसूत्रं पदान्ते रेपान्तवकारान्त धातोः यदा पदस्य अन्ते भवति तत्र उपधायाः इकः दीर्घः। अलिच इति सूत्रेण हलिपरे अपि उपधायाः रेपान्तवकारान्त धातोः उपधायाः इकः दीर्घः भवति। उपधायां च इति अत्र उपधाभूत रेपवकारो तस्य तस्य पूर्वः इकः अस्ति चेत् तस्य दीर्घः भवति, दीर्घादेशः। अनन्तरं प्रत्ययः अधिकारसूत्रं तस्य व्याप्तिः दृष्टं तृतीय पंचम अध्यायस्य अन्तिम पादस्य पर्यन्तम्। अतः तस्य व्याप्तिः बृहत् अस्ति। तस्य व्याप्तिः प्रथम तृतीय अध्यायात् आरभ्य पंचम अध्यायपर्यन्तम्। अतः तस्य व्याप्तिः त्रयः अध्यायः तस्य त्रयाणाम् अध्यायानां प्रत्येकं सूत्रे प्रत्ययः इति तत्र भवति। तत्र प्रत्ययः इति पदं तत्र भवति इति ज्ञातव्यं। तदेव अधिकारः। परश्च कुत्र प्रत्ययः भवति? धातोः प्रातिपदिकात् परः, धातोः परः भवति। धातोः परः इति तृतीय अध्याये, चतुर्थ अध्याये तथा पंचमाध्याये प्रातिपदिकात् परः भवति। प्रत्ययः इति अधिकारसूत्रं तिस्त्रिषु अधिकारेषु व्याप्तिः अस्ति। तद्वत् परश्चापि यत्र प्रत्ययः उक्तः अस्ति
कः प्रत्ययः परः भवति प्रकृतेः परः यदा प्रकृतिः धातुः धातोः परः यदा प्रकृतिः प्रातिपदिकं भवति प्रातिपदिकात् परः धातोः परः इति तृतीयाध्याये प्रातिपदिकात् परः चतुर्थ तथा पञ्चमाध्याये भवति इति ज्ञातम् आदिउदात्तश्च इति स्वरसूत्रम् धातोरेकाचो अलादि क्रिया समभिहारे यन् इति यत्र यङ् प्रत्ययः सनादि सनादिप्रत्ययः तेन नूतन धातुः निष्पद्यते तस्मिन् अर्थे इति अत्र उक्तम् तद् न आवश्यकम् अस्माकं कृते धातोः इति एव एतत् पदमेव आवश्यकम् अधिकार एतत् अनुवृत्तिरूपेण अन्येषु सूत्रेषु आगच्छति तेन प्रत्ययस्य सार्वधातुकसंज्ञा भवति तदर्थम् एतत् पदम् आवश्यकं धातोः इति अनन्तरं धातोः इति अधिकारसूत्रम् अस्ति धातोः इति अत्र एव 22तमसूत्रे एव उक्तम् अस्ति किमर्थं पुनः धातोः इति अधिकारः अस्ति धातोः इति 22तमसूत्रात् आरभ्य 90तमसूत्रपर्यन्तं धातोः इति पदस्य अनुवृत्तिः अस्ति किमर्थं पुनः 91तमसूत्रे धातोः इति पदम् अस्ति अनावश्यकं किल किमर्थम् अस्ति किं प्रयोजनं धातोः अधिकारस्य सूत्रस्य वदतु किं प्रयोजनम् अस्मिन् अधिकारे एव कृत् प्रत्ययः उच्यते कृत् प्रत्ययः कृदतिङ् इति सूत्रेण कृत् कः कृत् प्रत्ययस्य संज्ञा विधीयते न तु केवलं कृत् प्रत्ययस्य उपपदस्यापि तत्र उपपदं सप्तमीस्थं किल तदर्थम् अस्य अधिकारस्य सूत्रस्य आवश्यकम् अस्ति अस्मिन् अधिकारे एव ये प्रत्ययाः सन्ति तिङ्भिन्नः तेषामेव नाम कृत् न तु अस्य न तु धातोः इति 32तम सूत्रादारभ्य 90तमसूत्रपर्यन्तं तत्रापि धातोः अस्ति किन्तु ये प्रत्ययाः तत्र सन्ति तेषां कृत्संज्ञा न भवति धातोः इति अधिकारे अस्मिन् अधिकारे 91तमसूत्रमस्ति तस्मिन् अधिकारे एव ये प्रत्ययाः तिङ्भिन्नाः प्रत्ययाः सन्ति तेषामेव कृत् प्रत्ययः इति संज्ञा कृतितिङ् संज्ञा तत्र अधिकारे तत्र यानि सूत्राणि सन्ति तत्र तेषु यस्य पदस्य सप्तमी विभक्तिः भवति तत् उपपदम् इति ज्ञातव्यम् अन्येषु अर्थेषु अपि सप्तमी विभक्तिः भवति यदा परसप्तमी हितसप्तमी अथवा विशेषसप्तमी किन्तु ये उपपद अर्थे प्रायः तत्र सप्तमी विभक्तौ यत् पदम् अस्ति तस्य उपपद संज्ञा भवति इत्यर्थः तत्र उपपदं सप्तमीस्थमिति सूत्रेण लस्य अनन्तरं लस्य इति लः इत्युक्ते किं लः इत्युक्ते प्रत्ययः एव प्रत्ययः परश्च कस्मात् परः धातोः परः न तु प्रातिपदिकात् लस्य इति कुत्र उक्तमस्ति धातोः अधिकारे एव लस्य लकारस्य लकारः इत्युक्ते दश लकारः एकादश लकाराः धातोः परः लकारः भवति तस्य स्थाने एव किं प्रत्ययाः भवन्ति एते प्रत्ययाः मूलप्रत्ययाः सिप्तसि सिप्तस्त बिप्स्मस्मिते मूलप्रत्ययाः प्रत्येकं लकारस्य विषये कश्चित् आदेशः
भवति तेन रूपे परिवर्तनं द्रष्टुं शक्यते। यथा तिप्त लङ्लकारविषये तकाराताम् मूलप्रत्ययः तु तिप् एव, किन्तु तकारः भवति तिप्तस्, तस् इति मूलप्रत्ययः, किन्तु लङ्लकारविषये परस्मैपद प्रथमपुरुष द्विवचनप्रत्ययः ताम् इति तत्र प्रत्ययस्य रूपं भिन्नम् अस्ति। तापि प्रत्ययः तिङ्प्रत्ययः एव। तैः सूत्रैः कश्चित् आदेशः परिवर्तनं कृत्य ताम् इति रूपम्, तथापि प्रत्ययः एव, सर्वे प्रत्ययाः एव। अनन्तरम् उक्तमस्ति धातोः ये प्रत्ययाः भवन्ति तेषां विभजनं द्विधा क्रियते, सार्वधातुकप्रत्ययः आर्धधातुकप्रत्ययः इति। सार्वधातुकः कः इति किं प्रत्ययः, गतिप्रत्ययः तिङ् 18, षित् प्रत्ययः तिङ् प्रत्ययः यस्मिन् प्रत्यये शकारः इत् वर्णः सः प्रत्ययः षित् प्रत्ययः। अतः तिङ् प्रत्ययाः षित् प्रत्ययाः च सार्वधातुकप्रत्ययाः। कति षित् प्रत्ययाः सन्ति? बहवः षित् प्रत्ययाः सन्ति। अत्र वदतु, सार्वधातुक षित् प्रत्ययः, सार्वधातुक षित् प्रत्ययः, न तु तिङ् षित् प्रत्ययः, तस्य कृत्संज्ञा अथवा सर्वेषां सार्वधातुक षित् प्रत्ययानां कृत्संज्ञा अस्ति वा नास्ति वा, वदतु। सर्वेषां न भवति। उदाहरणं चतुर्थ अध्याये चतुर्थ अध्यायस्य प्रत्ययः तु प्रातिपदिकात् एव भवति। प्रातिपदिकात् भवति। तत्र शत्रुशानच् कृत् शत्रुशानच् they are not think pratyas, krit pratyas. Really? Oh, new information for me. Oh, really? Oh no, they are what do you say? They are Chatra pratyaya, they shanachaya, are sarvadhatukam. I want to say they are sarvadhatukam. Shanach is sardhatukam. They shatra is sarvadhatukam. Shanach is ardhadhatukam. Shatra is sarvadhatukam. No, Shanach is sorry. Shatra Shanach will come under Sarvadhatukam only, no? Think Shit Sarvadhatukam. The Shatru has become really Shatru now. Shanach is ardhadhatukam. Apro Shatru is sarvadhatukam. Okay. Illa rendume Sarvadhatukam, no? Shakara think Shit Sarvadhatukam, right? That is not the question. Tatmana mama prashnaha. सर्वेषां सार्वधातुक षित् प्रत्ययानां कृत्संज्ञा भवति वा? कृत् प्रत्ययाः अपि सार्वधातुक कृत् प्रत्ययाः आर्धधातुक कृत् प्रत्ययाः इति अस्माकं कृते अवगमनार्थं विभक्तुं शक्यते। सार्वधातुक कृत् आर्धधातुक कृत्। आर्धधातुक कृत्, कृपया ध्यानेन शृण्वन्तु। सार्वधातुक कृत् आर्धधातुक कृत्, न तु षित्। किंचित् सार्वधातुकम्।
तिंशित् सार्वधातुकम् तिङ् प्रत्ययः तु सार्वधातुकप्रत्ययः एव वयं जानीमः सम्यक् 18 प्रत्ययाः सार्वधातुकप्रत्ययाः एव भवतु सार्वधातुककृत् इत्युक्ते यस्य अथवा यस्मिन् प्रत्यये शकारः इत्वर्णः सः सार्वधातुकप्रत्ययः कृत् प्रत्ययश्च उदाहरणार्थं शत्रु सार्वधातुककृत् किल शानच् सार्वधातुककृत् कानश् अन्य अन्यः अन्ये अन्यः प्रत्ययः एकः प्रत्ययः अस्ति तदपि सार्वधातुककृत् येष् इति एकः प्रत्ययः अस्ति तदपि सार्वधातुककृत् एव शद्यै शद्यैन् इति सार्वधातुककृत् प्रत्ययाः सन्ति चिन्तयामि 9 प्रत्ययाः सन्ति इति शत्रु शानच् कानश् येष् शद्यै शद्यन् कश् इति कश् इति 7 अनन्तरं केचित् श इति एकः प्रत्ययः अपि अस्ति तदपि अस्ति श इति चिन्तयामि 9 प्रत्ययाः सन्ति 9 सार्वधातुककृत् प्रत्ययाः 9 सार्वधातुककृत् प्रत्ययाः केचित् प्रत्ययाः सन्ति सार्वधातुकप्रत्ययाः किन्तु न तु कृत् उदाहरणं पार्वतीजी भवती उक्तवती चतुर्थाध्यायस्य न तु चतुर्थाध्यायस्य अस्मिन् अध्याये एव चतुर्थाध्याये अस्ति प्रातिपदिक तत्तु प्रातिपदिकात् अत्र एव कस्य सार्वधातुकसंज्ञा भवति धातोः परस्य ये प्रत्ययः भवति तेषामेव सार्वधातुकसंज्ञा आर्धधातुकसंज्ञा चतुर्थाध्याये तु प्रातिपदिकात् एव भवति प्रत्ययः अत्र तत्र अतः अत्र प्रातिपदिकं विषये न विचारं कुर्मः किल प्रातिपदिकात् परः एव ये प्रत्ययः भवन्ति तेषामेव नाम उक्तमस्ति सार्वधातुक आर्धधातुक इति सार्वधातुककृत् प्रत्ययाः 9 प्रत्ययाः सन्ति केचित् प्रत्ययाः अपि सन्ति सार्वधातुकप्रत्ययाः किन्तु न तु कृत् प्रत्ययाः ते उदाहरणार्थं शप् शप् कुत्र अस्ति सूत्रपाठे धातोः इति अधिकारसूत्रात् पूर्वं 3168 कर्तरि सार्वधातुके शप् अस्ति वा शप् अस्ति शन् अस्ति श्नु श्ना श्नम् इति अत्र अस्मिन् अधिकारे इत्युक्ते धातोः इति अधिकारात् पूर्वं तत्र केचित् षित् प्रत्ययाः सन्ति तेषां नाम सार्वधातुक एव सार्वधातुक कृत्वा न तु कृत् अकृत् अवगम्यते गणेश अंडर्स्टैंड शप् अस्ति शन् अस्ति श अस्ति श्ना अत्र केचित् प्रत्ययाः सन्ति किल तेषां नाम किं सार्वधातुक एव सार्वधातुक प्रत्यय किन्तु न तु कृत् अकृत् सार्वधातुक अकृत् प्रत्यय अकृत् सार्वधातुक प्रत्ययाः धातो इति अस्मिन् अधिकारे 3191 तत्र एव ये प्रत्ययाः उक्ताः तेषां दिग्भिन्नाः तेषामेव कृत् प्रत्ययाः तत्र 9 सार्वधातुक कृत् प्रत्ययाः सन्ति अन्ये प्रत्ययाः आर्धधातुक प्रत्ययाः आर्धधातुक कृत् आर्धधातुक कृत् तद्वत् अत्रापि इदानीं वदतु उदाहरणार्थं
यक् अस्ति यक् प्रत्ययः सार्वधातुके यक् भावकर्मणोः सार्वधातुके यक् यक् प्रत्ययस्य नाम किम् वदतु यक् प्रत्ययस्य 3167 धातोः अधिकारे 3191 is धातोः अधिकार. So it comes under after before धातोः अधिकार. So अकृत् अतः तस्य कृत् संज्ञा नास्ति सार्वधातुकः वा आर्धधातुकः वा वदतु given sarvadhatuke. यक् प्रत्ययः सार्वधातुक प्रत्ययः वा आर्धधातुकं वा वदतु सार्वधातुकं कामेश्वरी No, Tingshit sarvadhatukam, so it's not sarvadhatukam, but it is given sarvadha. where is given kutra The sutram itself is sarvadhatuke. It starts सार्वधातुके यक् न तु सार्वधातुकः यक् सार्वधातुके के means what it's not definition of yak what is this सार्वधातुके प्रत्यये परे धातोः परः यक् प्रत्ययः भवति इति उक्तम् अस्ति न तु यक् सार्वधातुकः एतत् न तु संज्ञासूत्रम् संज्ञासूत्रं वा एतत् न केल्वि केटा पोच यक् वदतु भगवतीजी कर्मणि प्रयोगे यक् तत्तु भवतु तत् किं तेन किं भवति यक् प्रत्ययस्य नाम किं कृत् प्रत्ययः वा न कृत् प्रत्ययः तस्य कृत् संज्ञा नास्ति सार्वधातुकं वा अधातुकं सार्वधातुकस्तु तिंशित् यक् न तु तिङ् न तु षित् अतः तस्य सार्वधातुकसंज्ञा नास्ति कुत्र अस्ति भवतु 3191 धातोः अधिकारात् पूर्वमस्ति भवतु तत्र अपि धातोः इति 32तमसूत्रात् अनुवृत्तिः अस्ति एव अतः धातोः इति प्रत्ययः धातोः इति विहितः किल प्रत्ययः यत् प्रत्ययः धातोः इति प्रत्ययः विहितः सः प्रत्ययः धातोः परः भवति अतः तस्य आर्धधातुकसंज्ञा एव किं क्लिष्टं वा एतत् Can you explain once again? यक् प्रत्यय is it कृत् प्रत्यय no number one it's clear Yes. why it is not कृत् It is coming before 3191. So therefore only not कृत् okay. धातोः इति 91तम अधिकारे ये प्रत्ययः तिङ्भिन्नः तेषां नाम एव कृत् सार्वधातुक यक् सूत्रस्य संख्या तु 67तमसूत्रं पूर्वमस्ति अतः तस्य कृत् संज्ञा नास्ति नंबर 1 राइट Okay. यक् प्रत्ययः धातोः परः भवति किल Yes. धातोः इति शब्दः अपि अनुवृत्तिरूपेण 22तम सूत्रात् आगच्छति किल धातोः धातोरेकाचो अलादे क्रिया समितिकारेषन् अत्र धातोः इति पदस्य अनुवृत्तिः कति सूत्रपर्यन्तम् अस्ति 90तमसूत्रम् अतः धातोः इति यक् प्रत्ययः धातोः परः विहितः अतः यक् प्रत्ययस्य किं नाम किम्
आदधातुक same आदधातुक कृत क्षम्यताम् आदधातुक प्रत्ययः न तु कृत तस्य आदधातुक संज्ञा अस्ति यत् प्रत्ययस्य कृत् संज्ञा नास्ति अंडर्स्टैंड Yes. तद्वत्येव अन्येषां प्रत्ययानां विषये अपि यथा पश्यतु तनादिकृम्यः उः अस्ति उ प्रत्ययस्य नाम किं कृत्वा न कृत् Which one? तनादिकृम्यः उः Eko. एकोनशीतितमसूत्रम् So it's before 3191, but it is under. under It comes var between 3122 to 3190. Therefore, it is akrut, but it is ardhadhatuka. yes simple that's what it is right you understand Yes. तद्वत् okay निङ् प्रत्ययः तस्य नाम किं का संज्ञा आर्धधातुकम् आदधातुक कृत्वा न कृत अकृत् तद्वत् ऋतेः इयन् प्रत्ययस्य संज्ञा आर्धधातुकं आर्धधातुकम् कृत्वा न कृत् अकृत् स्य लृट्लकारे भवति किल स्य विकरणप्रत्ययः तस्य संज्ञा का आर्धधातुक कृत्वा न कृत् तास् लुट्लकारे भवति धातोः परः आदधातुक अकृत् अतः सनाद्यन्तः धातवः इति अत्र ये प्रत्ययाः 12 प्रत्ययाः उक्ताः तेषु नामधातु प्रत्ययान् वर्जयित्वा अन्ये ये प्रत्ययाः सन्ति सनादि अत्र क्षम्यताम् तत् भवति वा वक्तुं शक्यते वक्तुं न ते प्रत्ययाः नामप्रत्ययान् वर्जयित्वा ये सनादिप्रत्ययाः तथा ये प्रत्ययाः अनन्तरं 34 सूत्रात् आरभ्य 90तमसूत्रपर्यन्तं ये प्रत्ययाः सन्ति तेषां सार्वधातुकसंज्ञा भवति अकृत् अपि अकृत् ते न कृत् भवति अवगम्यते किं वदामि इति सनादि प्रत्यय so many pratyas are there Okay. 12 pratyas Yes. तत्र सप्तमसूत्रे सना धातोः कर्मण समानकर्तृकादिच्छायां वा इति तत्र सन् प्रत्ययः अस्ति अनुवृत्तिरूपेण सन् प्रत्ययस्य का संज्ञा सप्तमसूत्रे No ardhadhatuka, no. no आदधातुक सप्तमसूत्रे न तु पञ्चमसूत्रे Neither, I am telling. not neither that is wrong I am saying It is ardhadhatuka. आदधातुक अस्मिन् सूत्रे सप्तमसूत्रे सन् प्रत्ययस्य आदधातुक Okay. संज्ञा न तु Okay. पञ्चमसूत्रे right Yes. सन् अत्र आदधातुक प्रत्ययः एव अकृत् प्रत्ययः न तु कृत् कृत्वा न कृत् Not. संज्ञा नास्ति this is one प्रत्यय among the सनादि प्रत्ययाः केच एते सर्वे नाम धातु प्रत्ययाः केच काम्येच number 2 then kyang number 3 क्विप सर्वप्रातिपदिकेभ्यः क्विप number 4 then यश number 5 then H already I think I told. Then Ning Pratyaya number 20, Puchavanda Chivarangi number 6, and 21, Undamishta Lakshna number 7, Young Pratyaya frequentative, Tadapi
आदधातुकम किंतु अकृत नंबर 8. Then चुरादिभ्यः निच तस्य का संज्ञा आदधातुक संज्ञा अस्ति तत् किंतु न कृत नंबर 9. Right, number 9. All these are Ardhadhatuka, but akrit pratyaya. akrut. So among the sun pratyas, all the sun, in fact, you can take all the sun, the sun pratyas. I said excepting the pratyas which are added to the pratipadika. Namadatun pratyaya vihaya. That means Keshi don't include that. Other pratyas you take which are added to dhatus, which are in these sanadi pratyas, 12 pratyas, and also dhatu, and also the pratyas which are mentioned after that sutra, 33 onwards up to 90. Whatever pratyas are there, they are, if they are not shita, they are sarvadhataka and they enjoy kritsanya. So, sorry, they do not enjoy kritsanya. Shmita, I'm gathering. Whatever pratyas are there, if they are not shita, they are adhatuka and they are akruta. Okay. You can write what are the krut pratyas, what are the akrut pratyas, what are sarvadhataka before 3191. What are the sarvadhataka pratyas, what are the adhatuka pratyas? Before 3191, all are akrut only. Okay. Pratyas classified as sarvadhataka, adhatuka. Yes. And after 3191, pratyas are enjoy kritsanya. And therefore, there also we have the classification sarvadhataka, adhatuka. Therefore, sarvadhataka krita, adhatuka krita. Okay. Shatrushanaj sarvadhataka krita. Tatavatu adhatuka krita. Tumun adhatuka krita. Tva adhatuka krita. Trich adhatuka krita. Right? सर्वे आदधातुके प्रत्ययाः सम्यक् अवगन्तव्यम्. तिंशित् सार्वधातुकम् आदधातुकं शेषः लिट् लकारस्य आदेशरूपेण ये प्रत्ययाः भवन्ति. मूलप्रत्ययः तु तिप्तसि सुप्तस्त मिप्पस्तस्. तेषु दानेषु ये प्रत्ययाः आदेशरूपेण आगच्छन्ति तेषां किं नाम आदधातुक संज्ञा. लिट् लकारस्य ये प्रत्ययाः भवन्ति तिङ् प्रत्ययाः तेषां नाम आदधातुक संज्ञा. तेषाम् आदधातुक संज्ञा अस्ति. तेषाम् आदधातुक संज्ञा. लिट् लकारे प्रथम परस्मैपद प्रत्ययानां स्थाने नल् लतुस् सुस् इति केचित् आदेशः भवति. तेषाम् आदधातुक नल् लतुस् उस् तल् लतुस् नल् व म आदधातुकाः एव. आशीषि अर्थे लिङ्गाशिष् धातोः ये प्रत्ययाः भवन्ति लिङ् लकारे ते अपि तेषां नाम अपि आदधातुक. तेषामपि आदधातुकसंज्ञा अस्ति लिङ्गाशिषि. अनन्तरं लः परस्मैपदं. लः इति षष्ठी विभक्तिः. लः इति लः परस्मैपदम् इति किं परस्मैपदसंज्ञा उक्तम् अस्ति. प्रत्ययानां लकारस्य स्थाने ये प्रत्ययाः भवन्ति के तिङ् प्रत्ययाः एव किल. तिप्तसि लस्य तप् तिप्तसि सिप्तस्त बिप्तस्. लस्य परस्मैपदसंज्ञा अस्ति. लस्य इत्युक्ते लकारस्य स्थाने ये प्रत्ययः तिबादयः आदेशाः भवन्ति तेषां परस्मैपदसंज्ञा अस्ति. किन्तु अपवाद संज्ञासूत्रमस्ति अग्रिमसूत्रं. किं तत् धनानावात्मनेपदम्. आकडरात् एकस्मिन् आकडरात् एका संज्ञा इति अस्मिन् अधिकारे वर्तमानत्वात् अत्र एकस्य
एका संज्ञा एव एका संज्ञा एव भवति। एकस्य बह्व्यः संज्ञाः न सन्ति, एका संज्ञा एव भवति। अतः तङानवात्मनेपदम् इति तङ् इति प्रत्याहारः, प्रत्याहारे ये प्रत्ययाः सन्ति तातां जता सतां तत्तु तिङ् प्रत्याहारे अन्तर्भवति किल। तेषां नाम परस्मैपदम् इति पूर्वमुक्तं। पुनः तङ् इति आत्मनेपदं, तङ् प्रत्ययानाम् आत्मनेपदसंज्ञा दत्ता अस्ति। तर्हि तङ् प्रत्ययस्य का संज्ञा अस्ति? परस्मैपदसंज्ञा वा आत्मनेपदसंज्ञा वा? आत्मनेपदसंज्ञा एव। किमर्थम्? आकारात् एका संज्ञा इति सूत्रे एकसंज्ञाधिकारे एव अस्ति, अतः तस्य एका संज्ञा एव भवति इति कारणात् तङ् प्रत्ययानाम् आत्मनेपदसंज्ञा। अत्र आन अपि अस्ति। आन इत्युक्ते शानच् कणच् एते अपि, एतेषां संज्ञा अपि आत्मनेपदं भवतु। एतावत् तदानुमात्मनेपदम् चिन्तयामि। पश्यामः 1400 तङानावात्मनेपदम्। पठतु पार्वती। तङानावात्मनेपदम्। तङानावात्मनेपदं तङानौ प्रथमा विभक्ति प्रथमा द्विवचनम् and then आत्मनेपदं प्रथमा एकवचनम्। अनुवृत्तिः लः 1499। अधिकारः आकडारात् एका संज्ञा 141। अनुवृत्तिसहितं सूत्रं लः तङानौ आत्मनेपदम्। सूत्रप्रकारः संज्ञासूत्रम् आत्मनेपदसंज्ञा। लकारस्य स्थाने विहिताः तङ् तथा आन इति आदेशाः आत्मनेपदसंज्ञकाः भवन्ति। आवली इयं त आतां झ थास् आथां ध्वम् इट् वहि महिङ् शानच् and कानच्। प्रत्याहारः तङ् इत्युक्ते त आतां झ थास् आथां ध्वम् इट् वहि महिङ्। लकार प्रत्ययानां स्थाने भिन्नैः सूत्रैः ये आदेशाः विधीयन्ते तेभ्यः तङ् इति प्रत्याहारस्थानाम् एव तङ् इति प्रत्याहारस्थानां नव आदेशानां तथा च आन इति स्वरूपिणोः द्वयोः आदेशयोः आत्मनेपदम् इति संज्ञा भवति इति अस्य सूत्रस्य आशयः। तम् इति कति प्रत्ययानाम् आत्मनेपदसंज्ञा? 9 प्लस् 2 11 प्रत्ययानाम् आत्मनेपदसंज्ञा किल। 11 प्रत्यया परस्मैपदं तदपि 11। कथं? सिप्तसि सिप्तस्त बिपस्मस् शतशानच् तस्यापि किल। तस्यापि परस्मैपदसंज्ञा। कथं परस्मैपद? शतशानच् कुत्र भवति? तस्मिन् स्थाने लटः लकारस्य स्थाने लः परस्मैपदम् इति उक्तं किल। लकारस्य स्थाने ये प्रत्ययाः आदेशरूपेण भवति तेषां नाम परस्मैपदम्। शतशानच् अपि लटः स्थाने एव भवति। शतशानचौ आदेशौ लटः स्थाने भवति किल। अतः कति प्रत्ययाः 11 प्रत्ययाः सन्ति, तेषां परस्मैपदसंज्ञा। तद्वत् अत्रापि 11 प्रत्ययाः सन्ति। 9 तङ् प्रत्ययाः आन 2 प्रत्यय शानच् कानच् इति 2 प्रत्ययो अस्ति। आहत्य 11 प्रत्ययाः, तेषाम् आत्मनेपदसंज्ञा भवति। लकारस्य स्थाने
भिन्नैः सूत्रैः आहत्य 22 आदेशाः विधीयन्ते। एतेषां सर्वेषाम् अपि लः परस्मैपदं 3481 इति पूर्वसूत्रेण परस्मैपदसंज्ञायां प्राप्तायां तेभ्यः एकादशानाम् आदेशानां प्रकृतसूत्रेण आत्मनेपदसंज्ञा विधीयते। इयम् आत्मनेपदसंज्ञा एकसंज्ञाधिकारात् पूर्वसूत्रेण उक्तां परस्मैपदसंज्ञां बाधते। अतः अन्ते एतेषाम् एकादशानाम् आदेशानां केवलम् आत्मनेपदम् इत्येव संज्ञा भवति। एते सर्वे 20 प्रत्ययानां नाम परस्मैपदम् इति उक्त्वा संज्ञानवात्मनेपदम् इति सूत्रेण तेषु 11 प्रत्ययानाम् आत्मनेपदसंज्ञा विधीयते। किन्तु एतत् सूत्रं कुत्र कस्मिन् अधिकारे अस्ति? एकसंज्ञाधिकारे। अतः एकसंज्ञात् अधिकारे वर्तमानत्वात् अस्य सूत्रस्य पूर्वसूत्रेण येषां प्रत्ययानां परस्मैपदसंज्ञा अस्ति ते येन सूत्रेण तङ्गानुवात्मनेपदसूत्रेण निषेधः भवति। अतः तेषां परस्मैपदसंज्ञा न भवति। एवम् एका संज्ञा एव आत्मनेपदसंज्ञा एव भवति। पूर्वसूत्रेण परस्मैपदसंज्ञां प्राप्तायाम् एव परसूत्रेण संज्ञा भवति। पूर्वसूत्रेण उक्ता संज्ञा बाधित्वा एव परसूत्र संज्ञा भवति। एतत् स्मर्तव्यं सर्वत्र। आकडात् एका संज्ञा अधिकारे सर्वत्र एतत् स्मर्तव्यम्। पूर्वसूत्रेण उक्ता संज्ञा निराकृत्य पूर्वसूत्रेण उक्तां संज्ञां निराकृत्य परसूत्रेण उक्ता संज्ञा भवति किल? पूर्वसूत्रेण उक्ता संज्ञां प्राप्तायां परसूत्रेण या संज्ञा उक्ता सः एव भवति। पूर्वसूत्रेण उक्ता संज्ञां न भवति। अतः अत्र कः नियमः? पूर्वसूत्रेणापि एका संज्ञा दीयते, परसूत्रेण अपि एका संज्ञा अन्या एका संज्ञा दीयते। तेन किं भवति? पूर्वसूत्र दत्ता संज्ञा बाध्यते, परसूत्रेण उक्ता संज्ञा एव भवति। तदेव अस्य अधिकारस्य तात्पर्यः। आकारात् एका संज्ञा अधिकारस्य अवगम्यते। सर्वत्र ह्रस्वं लघु दीर्घं च तद्वद् स्वादिषु असवर्णमस्थाने पदं यचिपं तत्रापि यचिपम् उदाहरणार्थं पश्यन्तु। यचिपम् इत्युक्ते किम्? कः अर्थः सूत्रस्य? यचिपम् and yakara. कस्य? सु आदिषु असर्वनामस्थाने असर्वनाम प्रत्ययानां यकारादि प्रत्ययाः अजादि प्रत्ययाः असर्वनामस्थान प्रत्ययाः तेषां नाम किम्? संज्ञा। पूर्व स्वादिषु असर्वनामस्थाने पदमिति उक्त्वा पुनः किम् उक्तम्?
स्वादिषु असरणमस्थाने यचिबम् अतः प्रकृतेः इत्युक्ते प्रातिपदिकस्य पूर्वसूत्रेण पदसंज्ञा उक्त्वा परसूत्रेण पुनः भासंज्ञा उक्ता अस्ति। कथम् एकस्य द्वे संज्ञे भवतः न भवति किल। अतः पूर्वसूत्रेण प्राप्तायां संज्ञायां किं भवति प्राप्तिसिद्ध्य पूर्वसूत्रेण प्राप्तायां संज्ञायां परसूत्रेण प्राप्ता संज्ञा यदा भवति परसूत्रेण अपि संज्ञा दीयते तर्हि पूर्वसूत्रेण या संज्ञा दत्ता तां बाधित्वा परसूत्रेण संज्ञा एव विधीयते। तदेव एका संज्ञाधिकारस्य तात्पर्यः। अवगम्यते? Yes. Yes, ji. Important. A thing will not just like that enjoy a sanya. Will enjoy a sanya, but only when it is again when it is given by a purva sutra, one sanya is given, and another sanya is given by the parasutra. Then only the parasutra, the following sutra will negate the sanya given by the previous sutra and get the new sanya. Otherwise, no. That is important. Shamitam Sharanji, can we not call this a Niyamana Sutra? It restricts the usage of La Parasmay Padam, isn't it? So it's a Niyamana Sutra. Nisheda Sutram, this is Apavada Sutra. We can't call it a not restriction. Restriction is not apavada. It is. Can we not call it Niyamana Sutra? It is restriction means then Tang or Ana doesn't enjoy Parasmay Padasanya at all. So it doesn't restrict the scope of something to what has been said before. Right? That is called restriction. Yeah. Like it's not restriction of La Parasmay Padam. Yeah, it doesn't do restriction. It is apavada. Clean apavada. Restriction. What is the example? Niyamana Sutrasya Udaharanam vadatu. Kutra asti. Karavasanayoho visarjaniyaha. Yeah. Right? Karavasanayoho visarjaniyaha. Kutra asti. Smarite kim? Kasya visarjaniyaha adesha bhavati. Repasya. Rori iti sutrataha repaha anuruti rupena agacchati. Karavasanayoho repasya visargadesha bhavati. Kila? Yes or no? I'm sure. We know that very well. Visarga. Punaha kim muktam rori. Punaha kim muktam rori. Rori ityukte roho ri. Roho ityukte kim? Rogo क्षम्यतां रोगो सुपि अतुरि रहरि इति सूत्रात् रह आदेशः रह अनुवृत्तिः भवति करवसन विसर्जनीयः सूत्रे अतः रेपस्य स्थाने विसर्गादेशः भवति कर् परे अवसाने परे इत्यर्थः किल 8350 पुनः किम् उक्तं षोडश सूत्रे रोगो सुपि रोगो इत्युक्ते किं तदपि रेपः एव किल सुपि प्रत्यये सुपि इत्युक्ते सुप् सप्तमी बहुवचन प्रत्यये परे रोहो इत्युक्ते रेपः एव रेपस्य स्थाने विसर्गादेशः भवति किल आम्बनव पंचादश सूत्रे किम् उक्तम् 850 सूत्रे विसर्गादेश कुत्र भवति रेपस्य स्थाने तत्र 16th सूत्रे अपि किम् उक्तम् सुपि सुप्रत्यये परे 73 प्रत्यये परे विसर्गादेश कुत्र भवति रेपस्य स्थाने एव यत् उक्तं
कर्मस्थानयोग विसर्जनीयः सूत्रेण तदेव उक्तं पुनः उक्तं किल? Yes or no? Yes. What is said by 8350 that alone is said by 8316. Then किमर्थम् एतत् सूत्रमस्ति? पुनरुक्तिः दोषः किल? What does the sutra do? Does the niyamanam of the repa which is born of ru replaced by visarga only when supratyaya follows, not when other pratyayas follow. That's the niyamanam. This is niyamanam sutra. Yes. So it is not apavada here. The same visarga adesha happens here, but that is not the case in the case of laha parasmay padam and prahanavatmane padam, right? Yes. Therefore it is apavada only, Apavada. It's not apavada to because niyamanam. Understand? Okay. Let's continue. yes. Parvati, एते एते एकादश आदेशाः एतादृशाः. One, thang iti nava adeshaः tiptasji sipthasmas sipthasmas mipvasmas ta atam jha thas atham dhvam idvahim mahing 3478 इत्यस्य सूत्रस्य तातां झ तास् आथां ध्वम् इड्वहि महिम् इति उत्तरार्धः एव तङ् इति प्रत्याहारेण निर्दिश्यते. अतः अस्मिन् उत्तरार्धे पाठिताः त आतां झ थास् आथां ध्वम् इट् वहि महिम् एते नव आदेशाः आत्मनेपदसंज्ञकाः भवन्ति. स्पष्टमेव. ओके जी. आना इति द्वौ आदेशौ लट् लकारस्य स्थाने लटः शत्रुशानचौ अप्रथमा असमानाधिकरणे अप्रथमा समानाधिकरणे 3-124 इत्यनेन विहितः शानच् इति आदेशः तथा च लिट् लकारस्य स्थाने लिटः कानज्वा 3-1-106 इत्यनेन विहितः कानच् इति आदेशः. एतौ द्वौ आदेशौ प्रकृतसूत्रेण आत्मनेपदसंज्ञकौ भवतः. एतयोः द्वयोः अपि दृश्यरूपम् आन इति अस्ति. अतश्च एतयोः युगपत् निर्देशार्थं प्रकृतसूत्रे आन इति शब्दः स्थापितः वर्तते. एतदपि स्पष्टमेव. Yes. That ana has come in the both representing both the pratyas. Okay. आत्मनेपदसंज्ञायाः प्रयोगः अनुदात्तङ्गितः आत्मनेपदं 1312 आत्मनेपदेष्वनतः 715 आत्मनेपदेषु अन्यतरस्यां 2444 एतादृशेषु सूत्रेषु कृतः अस्ति. संज्ञा प्रदेशः. ओके. कुत्र आत्मनेपदसंज्ञा सूत्रेषु कुत्र भवति, कुत्र किन्तु अत्र त्रीणि उदाहरणानि एव दत्तानि, किन्तु बहुषु स्थलेषु द्रष्टुं शक्यते आत्मनेपद संज्ञा. अनुदात्तङ्गितः आत्मनेपदं धातोः आत्मनेपदसंज्ञा आत्मनेपद प्रत्ययाः भवन्ति. केभ्यः धातुभ्यः? अनुदात्त ङितः अनुदात्ते ङकारः इत्यस्ति. ङितः धातवः ङित् धातुभ्यः अनुदात्त अनुदात्तेभ्यः धातुभ्यः किल? अनुदात्त ङितः आत्मनेपदं तत्र इत् अस्ति. अनुदात्तेभ्यः धातुभ्यः ङित् धातुभ्यः आत्मनेपद प्रत्ययाः भवन्ति इति कुत्र कस्मात् परः
आत्मनेपद प्रत्ययः भवति इति उक्तम्। आत्मनेपदेषु अनतः इति जकारः अस्ति किल त आतां च आत्मनेपदेषु अनदन्तात् अङ्गात् उत्तरस्य जकारस्य अत् आदेशः भवति, न तु अन्त्। तेन किं भवति आत्मनेपदविषये? ते आते अते, ते आते इति उदाहरणार्थं त्रयादिगणधातुः स्नाधातुः उदाहरणार्थं जानीते जानाते जानते लट् रूपम् तत्र तद्वत् आत्मनेपदेषु अन्यतरस्याम् इति सूत्रे अपि द्रष्टुं शक्यते। आत्मनेपदसंज्ञा आत्मनेपदपदम् अस्ति। सूचना येभ्यः धातुभ्यः केवलम् आत्मनेपदस्यैव प्रत्ययाः विधीयन्ते ते धातवः आत्मनेपदिनः। प्रातिपदिकम् आत्मनेपदिन्, प्रथमै एकवचनम् आत्मनेपदी इति नाम्ना धातुपाठे परिगणिताः सन्ति। धातुपाठे विद्यमानेभ्यः 200 धातुभ्यः प्रायेण 500 धातवः इत्युक्ते 25% धातवः आत्मनेपदिनः सन्ति। शेकडा, percentage in Sanskritam. What is the word for percentage in Sanskrit? In Kannada, Shekada we will tell. So, it's word. What's the word for percentage? Tata. Shataprayukta. We can use that also. Panchavimshati Ankaha Dhatavah. Like we asked, how much percentage you have secured the exam? Right? Yes. Good. Please read. Yes. One minute. So here. Atmanepadeshu Anyatarasya 2444. This is just from my 2444 is Atmanepadeshu. 24 have we seen Sutra. 24. 23 we know. Okay. 2440. Oh, Atmanepadeshu Anyatarasya. Oh, that is for Lung Lakara. That is for Lung Lakara, not for this. Okay, anyway. Please read. Okay. Laha iti anuvrittehe prayojanam. प्रकृतसूत्रे लह परस्मैपदं 3481 इति पूर्वसूत्रात् लह इति पदम् अनुवृत्तिरूपेण स्वीक्रियते। इयम् अनुवृत्तिः चानश् इति प्रत्ययस्य आत्मनेपदसंज्ञा निवृत्त्यर्थं कृता अस्ति। तच्छील्यवयोवचनशक्तिषु चानश् 3:129 इति सूत्रे तच्छील तत्साधुकारी तद्धर्म तच्छील तद्धर्म तत्साधुकारी इति अर्थेषु चानश् इति वयोवचनशक्तिषु चानश् प्रत्ययः भवति। There is some pratyaya called Jana pratyaya. Chanash. Tachiladi pratyaha. Tachila, tat dharma, tat sadhukari. It is Chila, that is the habit or tendency. Or tat dharma, it is the dharma, the duty, that is dharma. And tat sadhukari, that is dexterous in doing that particular kriya, the action. In this meaning, there are pratyayas are there,
which is the third chapter, second chapter, sorry, third chapter, the second pada. There are many pratyas under this. So one of the pratyaya is chanash. Chanash, okay. Tachilya, then Vayovachana. Vayovachana is age, and Shakti is the power, the capacity, the ability. Shaktishu, Arteshu, referring to the person, this Chanash pratyaya can be added. Then Tachilya is the Tadita Rupa of Tatshena. Yeah, Tachilya. Tachilya means it is understood all the three. Tachila, Tadharma, Tatsadhukari. Okay. Tachiladi pratyaya, Tachilya pratyaya. They are Krit pratyayas. Okay. Chanash pratyaya is that. Our Chanash is one of the Sarvadhat. Krit. Okay. It's okay. Three after 3191 it comes, so it is a Krut pratyaya. So Chanash, content of Shakaraha Itvarnaha Ataha Sarvadhataka pratyaya. Content of Shanash Anubandha Panayane Kimasti. Anayeva. Okay. Anayeva kila. Therefore it is Ana Tangano Atmane Padam. Tatra Ana asti kintu Chanash Tatra na Swikritaha asti. Ana ityukte kim? Shanach and what? What are the two pratyayas? Tatra Kanach. Shanach. Kanach and Shanach. Natu what? This is Chanash. Chanash. Chanash na tatra swikritaha asti. That is a Chanash, the different pratyaya, it is doesn't come in the place of lakara. Chanash, that's why he has given the sutra, Tachilya, Vayovachana, Shaktishu, Chanash. That is, Tachilyam is Tachila, Tat Dharma, Tat Sadhukari, Tachilyam. Tachilyam is, here Tachilya only said, not all the other three. Tachila di pratyaya, Tachilya di pratyaya means Tachila, Tat Dharma, Tat Sadhukari. Tachilya means, as I said, Tachilya, habit, a tendency, a disposition of a person to do the particular kriya, the action. Tadharma is referring to the person who thinks that it is a duty to do the kriya. Okay. Sadhukari means that person who is dexterous, ability, has got the ability, capacity to do that kriya. But yet, Tachilya only is mentioned, therefore, habit or tendency of the person to do the kriya. Referring to that person alone, Chanash pratyaya. Referring to the person, Chanash pratyaya is added to the dhatu, not in the place of lakara. Therefore, this doesn't enjoy. Therefore, it is not covered by Atmane Padasanya. Chanash pratyasya Atmane Padasanya nasti. Yata lataha shatra shanacho lataha stane laha parasmai padam iti uktamasti lasya लटः स्थाने शत्रु प्रत्ययः शानच् प्रत्ययः भवति किल तस्य संज्ञा अस्ति परस्मैपद संज्ञा आत्मनेपद संज्ञा किन्तु तद्वत् एव लिटः कानच् लिट्लकानश् लिट्लकार प्रत्ययस्य स्थाने कानच् प्रत्ययः भवति कानच् किल कानच् किन्तु शानच् न तु लकारस्य स्थाने कानच् किन्तु अत्र चानश् न तु लकारस्य स्थाने किन्तु एतेषु अर्थेषु धातोः परः भवति कर्तरि अर्थे डिनोटिंग द कर्ता चानश् प्रत्यय is added in this senses Tachilya Vayovachana Shaktishu. So and the stock examples are given. For example, the one who has a habit of tendency to eat. Bunjana, Bunj plus Chanash pratyaya. Not in the place of Lakara. So Bunj plus Chanash, we get Bunjana. Similarly,
Vayo Vachanartham. Vayo Vachana means Vayaha is age. So if you in the Kashika, the meaning is given. Vayo Vachana. Vayo Vachana means Vayaha is Sharir Avastha, Yavanadihi. So it referring to the condition of the body. Vayaha is referring to condition of the body. Therefore, example is given. Kavacham Bibranaha. The one who wears Kavacha. Kavacha means who will wear Kavacha, not the old man. Only the young warriors, the battle, they wear the Kavacha. Kavacham Bibranaha. Dhatu is Brana. Dhatu Bibranaha. Pratyaya is used. Similarly, Shatru Nignanaha, the one who has the capacity, the Shakti to destroy. Nignanaha, Handatu. The Pratyaya, Ganesh Pratyaya is added, referring to the person. So, Bibranaha, Nignanaha, Punjanaha. So, Lakarasya sthane natu bhavati, kintu dhatoho paraha eteshu arteshu. Tachilya, Vayovachana, Shaktishu, Arteshu, Chanash Pratyaha bhavati, Kartari arte. Yadyapi ana eva रूपम अनुबंध अपनयने आन एव इति रूपम तथापि एतत् तङ्गानुवात्मनेपदे इति आन इति तत्र तेन न उक्तं किमर्थं लकारस्य स्थाने न विधीयते किल चानश् प्रत्ययः धातोः परः एव विधीयते so therefore it is not included in ana. Please note, that's what he says here. लह परस्मैपदमिति पूर्वत्रात् लह इति अनुवृत्तिरूपेण स्वीक्रियते. Therefore, चानश् प्रत्यय आत्मनेपदसंज्ञनिवृत्त्यर्थं कृता अस्ति इयम् अनुवृत्तिः. So चानश् प्रत्यय इयम् अनुवृत्तिः. Why it is अनुवृत्ति is that this अनुवृत्ति of लह is there for the purpose of negating आत्मनेपदसंज्ञा to चानश्. Doesn't enjoy Atmanepada Sanya. It enjoys Sarvadhataka Sanya, it enjoys Krut Sanya, but it doesn't enjoy Atmanepada Sanya. To enjoy Parasmepada Sanya or Atmanepada Sanya, it must have been ordered in the place of some Lakara. Like Shatru and Shanash ordered in the place of Lat Lakara, and Kanash Pratyaya ordered in the place of Lit Lakara. But here Chanash is not ordering in the place of Lakara. When Lakara Anuvritti is there for Tangano Atmane Padam. If Lakara's Anuvritti is not there, then Chanash also should be considered. But it is there. Therefore, we cannot consider Chanash as Atmane Pada Pratyaya. Right? Yes. That's what he says. So, Tachilya, Chanash, iti sutra viktase Chanash ityasya drishya rupamana iti asti, parantu ayam pratyaya lakarasya sthana vidiyate. Apitu pratak rupena uttamattah. Pratak rupena is dhatoho paraha kartari arte Chanash pratyaha eteshu arteshu. Denoting in this meaning, referring to the person. Punjana means the person who has the tendency to eat. Dhatu Bhuj plus Chanash. सार्वधातुक प्रत्ययः अतः सार्वधातुक प्रत्यये परे कर्तरि गणविकरण प्रत्ययः भवति भुञ् धातुः कुत्र अस्ति कस्मिन् गणे रुदादिगणे अतः श्नं प्रत्ययः भवति तेन रूपं भुञ्जान. The person who has the habit of eating भुञ्जान, referring to the person. Understand? Okay. Not time, not kala, not because it doesn't come in the place of lakara. Lakara means lakara denotes time. Kala vachaka shabda, kala prakara veda vachaka shabda. Here referring to the person. Person, okay. Therefore, Chanash is not does not enjoy Atmanepada Sanya. Okay. Up to where you read? So this Asyam Sthitau Yadi Chanash. Asyam Sthitau Yadi Chanash Pratyayasya api Atmanepada Sanya abhavishyat tarhi Hana himsa gatyoho iti parasmaipadi dhatoho ayam pratyayah naiva yojayitum shakyam syat. Yena han dhatoho chanash pratyayantasya nignana iti rupasya sadhutva jnapane api badha agamishyat. Badha agamishyat. Agamishyat is a lung lakana. So nignana, the rupam is that. Nignana is the one who has the capacity, the shakti to kill. Shatrun Nignanaha.
the stock example given. So that Nignaha, the Padam, would not have been possible if you consider Chanash to be a Atmanepada Sanya, then Andatuhu, then Andatu Parasmepadi Dhatu. Then how it will get Nignana? Parasmepadi Dhatu, Parasmepada Pratyaya only should come, right? Yes. Therefore, Nignana will not come at all. That's a problem. This Rupam is not possible. This gets the Badaha Agamishat Tatamabu. Therefore, please read. तत् तथा मा भूत् इति हेतुना प्रकृतसूत्रे लह इत्यस्य अनुवृत्तिः क्रियते. This is the reason. That's what he's explaining. Why Lakara as Anuvritti is there for this room. Okay. If this is not there, then all will enjoy. All the Pratyas whose content is Ana will enjoy Atmanepada Sanya. If they enjoy Atmanepada Sanya, then the words like Jignana, etc., the derivation is not possible. You cannot explain how it is comes. Therefore, Lakara Anuvritti is important. Okay. Okay. अनया अनुवृत्त्या आन प्रत्ययस्य आत्मनेपदसंज्ञा तदा एव सिद्धा भवति यदा सः लकारस्य स्थाने विहितः वर्तते. Spashtam. Yes. Only when it is all in the place of Lakara, then only that Ana will enjoy Atmanepada-sanya. Atmanepada-sanya. Ana is the content of the Pratyaya. Yes. Any Ana. Only when it is ordered in the place of Lakara. Yes. अनेन चानश् प्रत्ययस्य आत्मनेपदसंज्ञायाः वारणं भवति येन परस्मैपदिनः हन् धातोः योगे अस्य प्रयोगः अवश्यं सम्भवति. That's the reason. So, Chanash Pratyaya is denied this Sanya, Atmanepada Sanya. Kashika. Kashika. Ganesh, please read. Same thing. Kashika. Tingiti. Not ting, tangiti. Sorry. Tangiti pratyahare navanam vachananam. Ana iti shanach kanacho grahanam. Purvena parasmai pada sanyayam praptayam tangana yoratmane pada sanya tangana yoho atmane pada sanya vidiyate ta atam ja thas atam dvam it vahi mahing anaha khalvapi Anaha kalu api. Anaha khalu api. Shanach kanachau la ityeva katiha nigranaha atmanepada pradeshaha anudatta nita atmanepadam. That is 1-3-12 ityeva madeha. Whatever we read is just Kashika summarizing, but whatever Kashika said, that only elaborated. You follow what is said in Kashika? Yes, whatever explained in detail is now as given as a summary. Short form. Precise form. Tang iti pratyaharaha navanam vachananam. Kriyapadam you have to supply santi. Tang pratyaya, how many tang pratyahara, how many pratyas are there? 9. And ana by that, how many pratyas? 2. So yoho grahanam, shanach kanachoho grahanam. So 9 plus 2, 11. Ekadasha pratyaha santi. Tesham nama atmanepada sanya. Tesham atmanepada sanya. Etena sutrena diyate. Purvena praptayam parasmaipada sanya. Praptayam tangana atmanepada sanya vidiyate. That is the condition. Eka sanya adhikara. Teke tanja vidyadayaha bhavatu. Ana iti shanach kamachau. That we have seen. Laha iti eva kimartam anuvati. Laha iti anuvati kimartam bhavati. Kati iha vignaha iti sentence. Kati iha vignaha iti.
Ashika always give counter example. You have to understand. Vignanaha iti Chanash Pratyanta Rupam na siddhyati yadi Chanash Pratyasya Atmanepada Sanya asti. Laha iti anuvritya Chanash Pratyasya Atmanepada Sanya Nishidyate Tena Katiha Nignaha Rupam Shuddham Bhavati. Siddham Bhavati. Understand? Sentence is difficult to understand if you have not read it before. Yes or no? Directly if you read, how will you understand this? Correct. Impossible is that. Laha iti anuvat, laha iti eva katiha niknaha. This is like a sutra. How you have to understand? Yes, true. Laha iti anuvritti is therefore Chanash, since it doesn't come in the place of Lakara, therefore doesn't enjoy Atmane Parasanya. This is what Patamanjali Nyayakara details elaborate a lot of examples. Atmanepada Pradeshaha, that From the three sutras they told about it, he has told here. Yes. Okay. So in detail. In Nyasa and Padamanjari and all, if you see the same thing would have been elaborated. He has not given much. Siddhanta Kampati. Tanpratyaraha Shanachkanacho Cha Eta Sanya Siddhu. Purva Sanya Apavadaha. Dinesh. What is said here? Apavada. Right? It's said Apavada. It's not Apavada. Niyama. It's not Niyama. Not It's Niyama. Apavada. Tanpratyaraha Shanachkanacho Cha Eta Sanya Siddhu. Taku Siddhanta Kampati also did the same. The important, so we read so elaborately so that we understand. Remember at least what is this means, sutra. Something will stay, right? Should stay in the mind. Yes. Then the next sutra. Tachilya and all you explained nicely, Jan. That this thing they have not given here. No? Maybe in that sutra, if we go, then we can. Tachilya, that three things. Shila, Shakti. In this sutra, only Tachilya is given. That is Tachilya Vayavachanesh Shaktishu. We will be seeing that after seeing this Lakara, you can see that Sarvadhataka Pratyaya. Okay. Please see, this is my document I did for the other class. If you have time, you can watch Sarvadhataka Pratyaya. Okay. 9 Krit Pratyayas I have explained. Sarvadhataka. Please see this document I prepared for them, but our case I will prepare detail. Chanash, Tachilya, do you see? Vayovachana Shaktishu Chanash. Okay. Kashika, Tachilyam, Tat Swabhavata, the tendency, that is the meaning. Vayaha, Sharira Avastha, Yavanadihi, whatever may be the Avastha. Okay. Shakti is Samarthyam. In this sense, after the Dhatu, Chanash Pratyaya will come referring to the person. Okay. Chanash Pratyaya comes after a verb, Dhatu, in expressing habit, age, or the ability. In the sense of Vartamana, that is also not letter. That is Vartamane letter, that is different. Okay. Vartamane lat pratyaya bhavati dhatoh paraha. Vartamane chanash pratyaya dhatoh paraha bhavati eteshu arteshu. In this following means, Tachilya artha is habit, Ayovachana is age, Shakti is capacity. So, example, Bhogam Bunjanaha. Bunjanaha referring to the person who has, by saying this, you see how much it is conveyed here. Bunjanaha is not in this case. See, because when you add Shanach, what is the form you get? Then also you get Bunjana only. The form of Shanach Antam, that is also Bunjana. But here we take the Bunjana to be Chan. Why? Because in this context, wherever maybe, suppose if you read Raghuvamsha, Kavya, give us some that, then you will come across such, suppose this word. Okay. Context, depending on the context, you have to take the pratyaya to be Chanash or Shanach. Okay. So here the person is referred to who has the tendency or the habit of enjoying the bhoga. Okay. So Bhogam Bunjanaha referring to the person
who has the habit or the tendency to enjoy. Therefore, it is doesn't referring to kala. I mean, referring to, doesn't come in the place of lakara. Let vartamane dhatoho paraha tachilyadishu arteshu kartari, referring to the person. This pratyaya is used. Okay. Form is same for Shanaj, but here it is meaning. Here it is different. Okay. Similarly, Mundemanaha, Bushayamanaha, this may look like Shanachanta. Content is same, therefore it may look same Mukkahama will come, Ane Mukh, etc. will come. Oh, okay. But Context, depending on context. context, we have to decide. Yeah, habituated to enjoy. That is what the person who is habituated to enjoy is called Munjanaha. Okay. Munjanaha is referring to the person who has a tendency to enjoy. Similarly, Vayochana, Kavacham Bibhranaha, from the Brudhatu, wearing an armor. So by that, who will wear armor? The person who is young person who is in the battlefield, or even old man also may wear. Okay. Bibhranaha. Shatru Nignanaha. So he has a capacity to destroy the enemies. Okay. So Nignanaha. So like that, this is Sarvadhataka Krit. So like that, Sarvadhataka Krit, as I told, Navakrit, Sarvadhataka Krit Pratyaha Santi. Those list are given here. Only if I think this playlist will have few files, only 4 or 5. If you have time, you will listen. Yes. These are the Krit Pratyas. Among them, Shatra Shanaj we already seen elaborately, right? Yes. Shanan is another Pratyaya. Krit, Sarvadhataka Krit. Chana Shanadar Kash, Sha, Yesh, Shaidya, Shaidyai, Shaidyan. So these are the Sarvadhataka, Nava Sarvadhataka Krit Pratyas. And Adhadhataka Krit Pratyas are many, which I am doing it, and we also will be doing later. Yes. So, Dashika is therefore just a very brief way, yes, said. Okay. Yes. Next sutra. Next sutra, we will stop here. Tinga has only one sutra, we saw Tangano Vatpane Padam. I explained the whole thing again. I hope it is not boring. From the very beginning, we saw. No, No, Sanjay, it's a revision. Revision. But all these things already we have seen. See, I mean, all these things means before probably I would have. But I think we have seen only Subanta. Subanta and Singha, definitely we have not have seen. But before. But how much you are explaining, sir, but we can't remember those things properly. That is the problem. When I say you remember, right, that is the thing. At least we can recall once upon a time we studied. See, you can remember only when you teach someone. You have to teach. Yes. It is our dharma to teach with whatever. Don't forget about your skill, ability, adalla secondary. You start, you know the subject matter, and you have the notes, and the listeners also will not be so much advanced. So you have to come down to that level, not hi-fi things, you cannot talk. And repeatedly you see, your basics will get strong. But the only thing is you have to find some really committed people who has value for this language and Vedanta, of course. So, minus Vedanta, this is, Vedanta is broad and this supports Vedanta understanding very well. Otherwise, see, in fact, the Thursday class I cancelled for some reason. I was reading Dakshinamurti Stotram. No. That Nijantargatam, this Tikakaras and some commentators really confused actually. That the Vishwam Darpana Drishyamana Nagari Tulyam, that example is such a good example, but how these examples are misunderstood by the students and also by the commentators and of course the teachers who interpret also, modern teachers, not Swamiji. Swamiji is exceptional, I tell you.
How beautifully he gives the meaning of the word Nijantargatam. That is why we can say Brahma Satyam Jagan Mithya. That Drishtanta also we can say Darpanaha Satyaha Drishyamana Nagari Mithya. But the Nijantargatam, the word, this, if you misinterpret, the whole vision will change. Whole vision change means that you cannot have, this is also truth, that is also truth, you cannot say. Truth is only one. But Sanskritam language as the, it gives it a different interpretation. That is why we have so many Advaita Sampradaya itself. We have Vivarana Sampradaya, Brahmati Sampradaya, and also here we have Drishti Srishti, Prakriya, Drishti Srishti Vada, Srishti Drishti Vada. So many, there are so many things. People will, one set of people will advocate this, and this all will problem. And of course, this another thing is the Holy Narsipur, that Swami Sachidananda, the Swami. Swamiji criticizes. Which is Swamiji criticizes because he says there is no avidya. Avidya adhyasa is a cause. And he is such a knowledgeable person. He has written books and books and books. So many books. Yes, Yes, he's saying adhyasa is the karanam. He doesn't say avidya. Wherever Bhashakara says that for that he gives adhyasa bhashya as a proof. Adhyasa is atasmin tatbuddhihi samsaraka. Then what about then sleep? Then sleep, you don't have adhyasa. Therefore, sleep, you should be muktaha. All these arguments will come. Swamiji dismisses. But his followers are so, very steadfast and tenacious to that his teaching. But our students, one of our Swamiji's senior student, has written a thesis on that, dismissing his theory. What I'm saying is, there are a lot of such things are there. So, you should have a very sharp intellect to understand this, and of course, grammar also. Because we explain the words, the sentences of the Acharya. So, they have to pay a lot of attention what it means, what sense, what pratyaya is used, what karaka, etc. Then only we can arrive at the vivaksha of the sentence. And that too, to give an English translation, that only Swamiji can do. Puja Swamiji has got no parallel at all. Beautifully, how he's understanding this. That's amazing. So, he could give that. So, what I'm saying is, so for all this, we should have the language. Correct. And it's so beautiful. It makes our buddhi very sharp, not very dull, always singing bhajans. It's okay. I'm not criticizing bhajans, but should have this also, right? Because jnanena eva moksha, we say, all those things, whatever we do, it is for purification of antakaranam. But ultimately, clear jnanam, apratibadda jnanam. Apratibadda jnanam means we need all these tools, right? Yes. All the Vedanga we required. It's Sanskritam, Vyakaranam was. It because it gives that sharpens our brain. Okay, therefore, Vyakaranam is important. Some of my batchmates and even some my seniors, they also think Sharanji is so much interested in Vyakaranam. Is this is even Swami Brahmanilanji says like that. He says, Sharanji, you are always interested in probing Sanskritam into depth. Why? She asked me. I said, I didn't say anything. Then she said, no, I don't mean that you don't study Vedanta. That's not my point. She said, I'm just saying anything. So I told, I like the subject. If I do it, I enjoy it. I understand Vedanta better. I said. So it's not that we do also, we have done, how many Upanishads we have done? Prakarana Granthas. We don't have any urgency to do everything and finally not remembering anything, not understanding Tatparya. Read slowly. Life is there. As long as we can learn, understand whatever we read, at least thoroughly. No confusion. Regard to whatever we learn. Takes time. Yes. Yes. Even Swami Tattvavidananda, he quotes many sutras in between the pravachanam. Yeah, he is a master in Sanskritam. And because of age, maybe would have forgotten certain things. Correct. Actually, my teacher Shankaranji, who lives in Mysore, he says he has forgotten Sutra. He's one who taught me because he has left,
into Vedanta, more of teaching, Vedanta teaching, therefore Sutra, Vyakarana he forgot. Again, he has to, not, he can recollect, it's not a big thing, but again, you have to invest time. Yes. But I'm not giving up Vyakaranam since the day I started pursuing Vedanta and doing it. And it helps me a lot. When independently, I can understand when the Bhashyam, I don't have to go to Tika and then confuse. Bhashyam itself, it makes very clear explaining. Of course, Tika and all, we take support other commentaries. So the point is, Sanskritam helps. How a word can be interpreted depending on the context. That is very important. Spend on that. Okay, we'll stop here. So how much ever you remember, whatever you remember, it is fine. So okay. Please you recall when I say something like what I said today. I don't think so. That many times we read, but still that we'll go through it again and again. So, please find some occasion or something to teach somebody. yes. If you are ready, if you are any one of you ready, tell me. I will tell my Swamiji, Saksha Swamiji. I will send you for teaching there. Swamiji, my student teacher, very much learned. They will teach the basics. Are you ready? 3 months goes there. But offline is difficult. Yeah, online we can think of. Yeah. No, the direct teaching there. Oh, okay. Direct. Like what I did last year. It's not difficult. I did 5 classes a day, in fact. Chanting also I did. And Sutram classes. Sutram class is only for those who are interested. And one is basic Sanskritam and one is medium Sanskritam. 4 classes every day. Family is there. Okay. Yeah. I'm just saying, you can Yes. start your own online class. Okay. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Guru Namaha Harihi Om Dhanyavadah. Sumati, you can discuss with your friends, Swami and my students at the discuss. Yes, Ji. Just weekly once. Yes, Ji. No, whatever we know, yeah, I used to tell them. And in fact, Soumyama ரொம்ப appreciate பண்ணுவாங்க. She'll always say, Sharanji, நீ கத்துட்டு இருப்ப அப்படின்ட்டு. So it's not that she will ரொம்ப appreciate தான் பண்ணாங்க ஜி. Only thing, she doesn't have time to teach. Even she wanted to teach grammar, but முடியல அவங்களால. நைட் ஒரு கிளாஸ் வச்சிருந்தாங்க. Yeah. And plus அதான் homework கொடுத்தா ஆனா ரொம்ப கிளாஸ் பேக் டு பேக் I really don't know how you take G, but எங்களால பேக் டு பேக் கிளாஸஸ் நிறைய ஆயிடுச்சுன்னா கஷ்டமா இருக்கு. But it can slowly it can develop. Find at least one good person student and start teaching them. I'm just doing it for a 7th standard boy. He had second language Sanskrit. So grammar, I was just thinking of you. I mean, Sanskritamla அப்படி பேச முடியல, but in English I used to teach him. அவனோட 7th standard and he got 94% இந்த வாட்டி. Oh, super. So இப்போ he is going to 8th standard. இப்போ 8th போனா அவன் என்ன இருக்கு பார்க்கணும். இனிமேதான் அவனோட books வந்தா I will see G. But grammar வந்து ரொம்ப ஈஸியா இருந்தது. Thanks to you G. I always think of you. என்னோட இவ்வளவு தூரம் கிராமர் வந்ததுக்குன்னா நீங்க தான் ஜி. அதே மாதிரி மொத்தம் please teach, continue this tradition of passing to the next generation. And என்னோட cousin who is in US, I just told her, வேணா நான் உனக்கு பேசிக்கா சொல்லித்தரேன் கிராமர் அப்படிதான் ஆரம்பிச்சிருக்கேன். Every Sundays. Slowly it will start. Ganesh, you also please do. There. Rameshwaraji, you can all please. You have time, you can start each student. Dhanyavad. Dhanyavad.